छायाचित्राणि सर्वाणि ओम स्फटिकवर्णं मौक्तिकीमक्षमालामृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरुगकक्षं चन्द्रचूडं त्रिनेत्रं विदधविविधभूषं दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। ईशानवरन्द्रगा हृदयगो वास्तुर्गणेशो मनः शब्दाद्या गुरुवासमीदशकं गुरुवासमीत्वाधारशक्त्यात्मकं स्वाधारशक्त्यात्मकं चित्ते गोवत विमर्शशक्तिसहितः षड्गण्यमङ्गावली लोकेशः करणानि यस्य महिमा तं नेत्रनाथं नेत्रनाथं स्तुमः। स्तुमः। पठ्यताम्। छायाचित्राणि सर्वाणि दूरदृष्टिप्रसारादयः यस्मिन् स्फुर्ति नश्यन्ति नेत्रोद्योतं तमाश्रये। श्रीदेवी उवाच कथितं देवदेवेश प्राणिनां हितकाम्यया अमृतेष्विधानं तु सर्वरक्षाकरं परम् इदानीं श्रोतुमिच्छामि सञ्चयो मे हृदि स्थितः दृष्टिपातं प्रकुर्वन्ति मनुजे मातरः सदा स्तोतादिभ्यो यः प्रमेयफलान्वितः छायाचित्रेण बाधन्ते योगिन्यो बलवत्तरः अत्यन्तमलिनास्ति प्रानिस्त्रिंशा निर्भया दृढः हिंसकः सर्वजन्तूनां बालानां च विशेषतः। छायाछिद्र अस्य छाया विभ्रंशकः इत्यपि नाम भवति। छायाछिद्रकारिणः छाया विभ्रंशकाः अपि भवन्ति। ते अतीव नृशंसाः और क्रूरा भवन्ति। विशेषतया बालकानां कृते बहु बाधां कुर्वन्ति। तेषां निवारणाय कश्चित् उपायः भवति इति देवी पृच्छति। पठ्यताम्। न संख्या विद्यते तेषां तत्रोपायं वदस्व मे छायारूपं छलं यत्तदृष्टिपातच्छलं तथा प्रकुर्वन्ति सदा देव छाया सा कथिता स्मृता दृष्टिपातभयं किं वा कथं वापि निवर्तते एतत्सर्वं समासेन प्रासादाद् वद शूलधृक्। श्री भगवान उवाच श्रूयतां सम्प्रवक्ष्यामि छायायाश्चैव निर्णयम् अप्रमेयाः यनन्ताश्च मातरो बलवत्तरा भूताश्च विविधाकारा यनन्ताश्च महाबला यक्षा रक्षः पिशाचाश्च ये चान्ये हिंसका दृढा न संख्या विद्यते तेषां कोटिभेदेन संस्थितः। संक्षेपेण प्रवक्ष्यामि मुच्यन्ते येन बालकः स्त्रियश्च मनुजा वापि नृपत्न्यश्च तत्सुतः यथा त्यजन्ति बलिनो यागव्रतपरायणः मन्त्रसन्नद्धदेहाश्च यप्रमेयबलान्वितः स्वकल्पे समुत्पन्ना नानाजन्मसहस्रशः सर्वहिंसकः क्रूरः सर्वकालं जिघांसवः यागार्थमुद्यतः सर्वे भैरवानुचरा सदा तच्छक्त्या बलिनः सर्वे तत्तेजो बलहितः पशुपहारेण तोषयन्ति महाव्रतः महाभैरवरूपं यत् स्वछन्दं कृतवानहम् दैत्यानां तु पदार्थाय देवानां स्थापनाय च
इन्द्राद्यास्तु यदा देवा सर्वदैत्यैरुपद्रुतः निद्राविता यदा दैत्यै सदाहं संस्तुतस्तुतैः ब्रह्माद्यैर्विविधैर्स्तोत्रैर्मया तेषां हितार्थतः महाभैरवरूपं तत्स्वच्छन्दं तत्सुकृतं ततः विद्रावणाय दैत्यानां देवानां स्थापनाय च तदर्थं च ग्रहभूता मातरो निर्मिता मया जित्वा तं शत्रुसन्दर्भं कृतार्थास्ते तदन्तिकम् आगतः प्रार्थयन्ते स्म विनाशभयहेतुतः भगवन् देवदेवेशास्माभिस्तोषितो यसि तुष्टेन देवदेवेन यत् कार्यं तत्प्रसादतः गुरुदेवेति चोक्तं तैः सदा ते तु वृता मया अजेया वरदानेन प्रार्थयन्तो महाबला एवं भवन्ति मे सर्वे यथा सृष्टा मया पुरा ततः प्रभृति तैः सर्वैर्जगत्स्थावरजङ्गमम् ब्रह्मपीडितं सर्वं तिर्यं मानुषदैवतं देवान् केचित् जिघासन्ति भूता स्वर्गे महाबला पश्यान् बलिनोऽन्ये च जिघांसन्ति समन्ततः तिर्यं योनिश्च विविधा जिघासन्ति तथा पुरा असङ्ख्यातास्तु ते प्रोक्ता यप्रमेयबलोत्कटः पुनः स्तोऽहं देवैश्च प्रजापतिपुरःसरैः तदा चित्ता मया सर्वे भूताश्च बलवत्तरः आतरो भीमरूपाश्च भयभीता मदन्तिकम् आज्ञाविधायिनः सर्वे किं कुर्वाणः समागताः मया क्रुद्धेन देवेशि मन्त्रकोट्यो वनेकशः भवकार्यविनाशार्थम् अर्थिनां च ग्रहेषु च एव शक्तिप्रभावेण मननत्राणधर्मिणः मन्त्रकोट्यो यनेकास्ता मया सर्वाधिकारिकः बलभयाद्भीता आगतास्ते मदन्तिकम् तदा मया ते विक्षिप्ताः स्थलेषु च जलेषु च दिगन्तरेषु शून्येषु मदज्ञावशवर्तिनः बलिकामास्तथा चान्ये भोक्तुकामास्तथा परे रतिकामा हन्तुकामा वातजः पित्तजः परे श्लेष्मजः सन्निपातोत्था भूता विविधरूपकः नियोक्तास्ते तु बलिनो मर्यादावशवर्तिनः मदुक्तमन्त्रमुद्राभिर्ध्यानैश्च विविधैः सदा पञ्चस्तोतो विनिर्भिन्नं शृण्वन्ति यदा प्रिये तदा सर्वे वित्रवन्ति पलायन्ते दिशो दशः निदानैर्बहुभिर्देवी विभासन्ति नरान् पशून् दुराचारं दुरात्मानमशुचिं पुरुषाधमम् मातापित्रोरसन्मानात् तथा अध्ययनवर्जनात् येषां व्याकोपः कथं भवति इति अग्रे वक्ष्यति। मातापितरोरसम्मानात् तथा अध्ययनवर्जनात् अध्ययनात् स्वाध्याये प्रमादेत अतिस्त्रीगमनात् चैव अतिस्त्रीगमनात् च विशेषतः शिवत्वात् च विशेषतः अतिस्त्रीगमनात् च एव शिवत्वात् च विशेषतः अकाले मैथुनान् मोहभयात् संभ्रमणात् तथा संध्या विवर्जिता ये च संध्या मैथुन सेवी
सेवकः भोजनाध्ययनं निद्रां सन्ध्यायां ये च कुर्वते अकामिनिः कामयन्ते गुरुदारांश्च ये प्रिये प्रध्वंसयन्ति बलिनो बलाच्चैवान्ययोषितः अथान्ये सत्यवक्तारः प्रभुद्रोहकृतो शुभः अनुक्तैः पापचरितैर्ये नरा संयुतास्तथा अनुक्तैः एतैरन्यैर्निदानैश्च। ये अत्र न उल्लिखिताः जी अनुक्तैः पापचरितैः ते तेभ्यः छायाछिद्रेभ्यः धर्ष्यन्ते। एतैरन्यैर्निदानैश्च गृह्णन्ते मानुषान् ग्रहाः यश्चैव तुतौ शिल्यादशौचाभक्षणात् तथोभय गुरुद्वेषात् भर्तरि व्यभिचारतः अन्यैरनुक्तदोषैश्च दूषिता मुद्रयन्ति ते। रुदतां चापि बालानां रात्रौ जागरणात् तथा उन्मत्तविद्रुता भीतास्त्रस्ता दोषैश्च दूषिता रुदुत्यः क्रोशमानाश्च मुक्तकेशाश्च दारुणा दुष्ट तेभ्यः गृहेभ्यः अभिभूता किं कुर्वन्ति इति लिखितं। ते रात्रौ जागरन्ति मुक्तकेशाः किं कुर्वन्ति? रुदतां चापि बालानां रात्रौ जागरणात् तथा उन्मत्तविद्रुता भीताः त्रस्ता दोषैश्च दूषिता उन्मत्ता भीता त्रस्ताः नानाविधेभ्यः दोषेभ्यः दूषिताः भवन्ति। ये इभ्यः ग्रहेभ्यः अभिभूताः सन्ति। रुदत्यः क्रोशमानाश्च मुक्तकेशाश्च दारुणा दुष्टपुक्तसचण्डाल स्पर्शे नैव तु दूषिताः शवस्पर्शात् तद्गमनात् तत्रस्थस्पर्शनात् तथा तद्दुष्टसाहचर्याच्च तद्वार्तानुगमास्तथा अशौचाद्यैस्तथानेकैर्दुष्स्पर्शैश्चापि दूषितः। अशौचम आशौचम जी अशौचात् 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 जी अशौचात् शौचराहित्यात् जी दुष्टा अशौचात् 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 अशौचाद्यैस्तथानेकैर्दुष्स्पर्शैश्चापि दूषितः दुष्टा स्त्री पुरुषो वाथ स्नात्वा छायां प्रपातयेत् बालानां भूपतीनां च तत्पत्नीनां तपस्विनां छायाच्छिद्रेण भूताश्च मातरो बलवत्तरा दृष्टिपातं प्रकुर्वन्ति लब्धछिद्रा हि हिंसकः रौद्रां दृष्टिं पातयन्ति बालानां च जिघांसया पापिष्ठाश्च दुराचारा भूतैर्ग्रस्ता ज्वरादिभिः तथोन्मत्ता दुष्टचित्ताः पापाचारा सुदुःखिताः बुभुक्षिताः मत्सराश्च शत्रवो धैर्यगर्विताः एते चान्ये च बहवो दृष्टिं सम्पात्य भीषणां पश्यन्ति यदि बालानां पूर्वोक्तानां च सर्वशः दृष्टिपातं ततो जातं ज्ञात्वा श्रेयः समाचरेत् तत्क्षणं न विलम्बेत स्वल्पेनैव कृतेन हि साधन्ते। यदानीमपि
यस्य छलछिद्रादि दूषणं भवति तत्क्षणात् एव तस्य चिकित्सा विधेया तस्य कृते अग्रे यद् वक्ष्यति उपायः अस्य प्रशमनार्थं तत् करणीयम् अस्मिन् विलम्बः न करणीयं नो चेत् ग्रहाः बालकं न मोक्षन्ते राजयोषित जनां बालकं वा अग्रे पठ्यताम् बाधन्ते नैव दुष्टानि उषित्वा बाधयन्ति ते न विलम्बस्तदा कार्यः सद्य एव समाचरेत् सर्वौषधैः सुप्रशस्तैर्बहुभिर्मङ्गलान्वितैः पञ्चगव्य वा तत्र मन्त्रयुक्तेन कारयेत् स्नानं सौभाग्यजननं सर्वदोषभयापहम् आचार्यो मन्त्रकलशं पूर्ववद्विधिचोदितम् ददाति सद्यो बालानां प्रोक्तानां च सर्वशः सद्यः श्रेयस्करं पुण्यं शान्तिदं पुष्टिदं ध्रुवम् यदा यनन्तास्तत्र मातरः सन्निधानतः या सन्ति तदा सत्यो महामात्रिः प्रपूजयेत् ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणि चामुण्डा सप्तमातरः एतास्तु मातरः सप्त पूजयित्वा शिवं भवेत् समस्तमातृचक्रस्य योनयस्तः प्रकीर्तितः विपूजितमात्राभिरुपहारैः पृथक् विधैः कृत्सनो मातृसमूहस्तु तुष्टो भवति तत्क्षणात् प्रधानः सर्वमातॄणामेता सप्त प्रकीर्तितः चित्तरक्तपीतकृष्णैः पुष्पैर्नानाविधैस्ततः पायसैः कृसरैः मत्स्यैर्लेह्यैः पेयैरशेषतः चतुर्विधेन मांसेन घस्मरैर्बलिभिस्ततः पूजयित्वा तु बालानां सद्यः श्रेयो भविष्यति तस्मात् प्रधानयागेन गुणभूतास्तु देवतः युक्ता भवन्ति सर्वत्र सद्यः श्रेयो यवाप्नुयात् विंशतकोटिसहस्राणां स्वाङ्गुष्ठान् मया विनायकानां घोराणामग्निज्वलिततेजसां यदि तैर्विघ्नितः कश्चिदभिभूतो भवेन्नरः पुत्रादिदैवतं पूज्यो विघ्नेशस्तु विनायकः अन्यतन्त्रोपचारेण अनयोगेन पूजयेत् मोदकैर्विविधैश्चित्रैर्बलिभिर्भस्मरैस्तथा विनायकादिपादायां गणनाथं पूजयेत् इति तस्य विधानं गणनाथं कथं पूजयेत् इत्यस्य विधानम् उच्यते मोदकैर्विविधैश्चित्रैर्बलिभिर्भस्मरैस्तथा भूरिमद्यैस्तथा मांसैरक्तपुष्पविलेपनैः सर्वेषामेव वासांसि स्वरूपाणि प्रदापयेत् हेमरत्नानि धातूंश्च दीपांश्चैव प्रदापयेत् स्वेन स्वेनैव रूपेण सर्वं सर्वेषु दापयेत् विघ्नैः प्रमुच्यते साध्यस्तत्क्षणात् नात्र संशयः यदि भूतग्रहैर्घोरैर्मुद्रितो बलिभिर्नरः तदा भूतेश्वरो याज्यः पूर्वोक्तेन विधानतः राक्षसैर्विविधैर्यत्र प्राणिनो भाविता ध्रुवं
यदा रक्षैरसङ्ख्यातैरविभूतो भवेन्नरः तदा वै श्रवणं शीघ्रमिष्ट्वा मोक्षमवाप्नुयात्। यक्षेण तु गृहीतस्य अट्टहासादिलक्षणम्। राक्षसेन अभिभूतस्य किं लक्षणं गन्धर्वादिभिः अभिभूतस्य विनायकेन अभिभूतस्य किं लक्षणम् इति जी लक्षणैः ज्ञात्वा एकस्य बाधा वर्तते तदनुरूपं तस्य चिकित्सा भवति। जी। अष्टयोन्यो यदा देव्यो विरुद्धा यत्र कुत्रचित् तदा तु भैरवं यागं कृत्वा श्रेयः समाप्नुयात्। अन्तर्बलिः प्रदातव्यः सर्वेषां भूरिह स्मरै तथा बाह्ये बलिः क्षेत्रे दातव्यः श्रेय इच्छता। अन्तः बलिः स्वगृहे भवति, बाह्यः बलिः चत्वरादौ, जी चत्वरे यद्वा यत् चतुष्पथे। जी अच्छा अच्छा। अरण्यके बलिश्चान्यो महिषाद्यैस्तथा चकैः विविधैस्तु बलिं कुर्यात् सर्वेभ्यस्तु प्रदापयेत्। नदीतीरे श्मशाने वा यटभ्यां मातृमण्डले प्रातर्मध्याह्नकाले च सायं चैवार्धरात्रतः बलिस्तेभ्यः प्रदातव्यस्तेन तृप्ता भवन्ति ते। उदकं यन्नमिष्टं च भूरि तेभ्यः प्रदापयेत् तेन तृप्तास्तु ते सर्वे सर्वश्रेयफलप्रदा भवन्त्यविततं भद्रे मातृवत् पालयन्ति च। स्मृतिर्मोजो जयं वृद्धिं वपुरायुर्यशः सुखम् नष्टं बलेन सर्वेभ्यो दद्यात् तेन बलिः स्मृतः। एवं मृत्युचिता सर्वं कर्तव्यं सर्वसिद्धिदम् स्कन्दग्रहगृहीतानां बालानां पीडितात्मनां रतिग्रहैस्तथा नार्यो यविभूता क्वचिद्यदा कार्तिकेयस्तथा याच्य पूर्वोक्तविधिना ध्रुवम्। रतिकामिग्रहेण यदि नार्यः ग्रस्ता भवन्ति तदानीं कार्तिकेयः भगवतः स्कन्दस्य अर्चना जी विधेया। जी अग्रे चित्रं क्षिप्रं ताश्च प्रमुञ्चन्ति स्कन्दाद्या ये शिशुग्रहा यस्मिन् कुले यदंशेन मुद्रितः कीलितः क्वचित् तत्कुलेनैव चेष्टेन सर्वदोषैः प्रमुच्यते। तदर्थेन मया सर्वं रहस्यं प्रकटीकृतम् अस्मिन् तन्त्रे तु सर्वेषाममृतं च विधानतः सर्वतन्त्रेषु सामान्यो मृत्युजितप्रकटीकृतः सर्वेषां हृदयं गुह्यम् अप्रकाश्यं महाद्भुतम् न केनचिदहं पृष्टः न ख्यातं कस्यचिन्मया रहस्यं सम्प्रदायश्च सर्वश्रेयः सुखावः। साधकास्तु प्रसन्ना ये भक्तायाराधयन्ति च सर्वदुःखविमुक्तास्ते सत्यं मेनानृतं वचः। अनेनैवात्मनः कार्यं सर्वदुःखनिवारणं भक्तानां स्वसुतानां च स्वदाराणां च कारयेत् शिष्याणां च भक्तानां नान्यथा तु प्रयोजयेत्। सर्वाश्रम गुरुत्वाच्च भूपतीनां च सर्वदा तत्सुतानां च पत्नीनां कर्तव्यो हितमिच्छता नित्ये नैमित्तिके काम्ये शान्त्यर्थं कारयेत् सदा मुखे प्रक्षालिते नित्यं तिलकः श्वेतभस्मना
यः अस्य रक्षादिकं करोति जी सः कीदृशः स्यात् इति ते तस्य आचारं तस्य दैनन्दिनं किं करणीयं तेन अस्मिन् उच्यते। मुखे प्रक्षालिते नित्यं तिलकः श्वेतभस्मना हम्म। सत्ताभिमन्त्रितः कार्यो मातृदोषनिवृत्तये। समा सप्ताभिमन्त्रितः ये मृत्युंजय मंत्रेण जी सप्तवारं विमृत्य जी सप्ताभिमन्त्रिता कार्यः मातृदोष निवृत्तये। निवृत्तये। समालम्बनपुष्पं वा ताम्बूलेनाभिमन्त्रितं और ये दीयते। स्कन्दग्रहेण यदि गृहीताः बालकाः स्कन्दग्रहेण गृहीता भवन्ति रतिग्रहेण नार्याः विभूता भवन्ति जी येषां कृते पृथक् रक्षाविधानं वर्तते। जी समालम्बनपुष्पं वा ताम्बूलेनाभिमन्त्रितं हम्म। दीयते यस्य तस्यैव न हि सन्ति अहिंसका। हम्म। भोजनं च विमन्त्रेत मन्त्रेणानेन मन्त्रवित्। हम्म। उभयोः पार्श्वयोर्मध्ये भुञ्जानोऽमृतमश्नुते। हम्म। सर्वव्याधिनिर्मुक्तास्तिष्ठते नृपदीक्षितौ। हम्म। अथ क्रीडनकालेषु गजाश्वसहितस्य च हम्म। अस्त्रक्रीडासु सर्वासु रक्षार्थं कलशं यजेत्। हम्म। क्रीडार्थं विजयार्थं च रक्षार्थं हिंसकादिषु हम्म। यस्मात् दुष्टाश्च बहवो जिघांसन्ति नृपादिकम्। हम्म। तस्मात् रक्षा प्रकर्तव्यः सर्वश्रेयस्करी शुभा। हम्म। ततः सुप्तस्य नृपते रक्षार्थं कलशं यजेत्। हम्म। रौप्यं चौषधीसंयुक्तं चन्दनागुरुलेपितं हम्म। क्षीरेण चाम्बसा पूर्णं यजेन मृत्युजितं परम्। हम्म। सर्वश्वेतोपचारेण पुष्पधूपार्घपायसै हम्म। अग्रे स्थिता महानिद्रा जगत्सम्मोहकारिणी। हम्म। सुखार्थं नृपते रात्रौ जीर्णार्थं भोजनादिके हम्म। आरब्धा देवदेवेन आज्ञां दत्त्वेतु भावयेत्। हम्म। ततो रात्रिं समग्रां तु तिष्ठेद्वैनिद्रया सह हम्म। यक्षः रक्षः पिशाचात्यैर्दुःस्वप्नैर्मातृसम्भवै भयैः सन्त्रासदुःखैस्तु मुक्ततिष्ठेद्यथा सुखम्। हम्म। लोकपालेषु शास्त्रेषु रक्षार्थं नृपसन्निधौ हम्म। पूजनं शास्त्रेषु चार्घपुष्पात् अस्त्रसहितेषु अस्त्रसैनिक। जी अस्त्रसहितेषु लोकपालेषु नृपसन्निधौ ये राजरक्षाया प्रकरणं भवति जी राज्ञां सन्निधौ पूजनं चार्यपुष्पाद्यैः पूजनं च अर्घ्यपुष्पाद्यैः कलशे पूजने मदिः पूजिते सति यस्येवं स्यात् ततः कुर्यात् जी यत्न यत्न यस्यैवं सततं कुर्यात् ज्ञानवान् दैशिकोत्तमः। ज्ञानवान् देशिकोत्तमः। पूर्वोक्तं समवाप्ति। राज्ञां ये रक्षाविधानं कथं भवति इतः अग्रे वक्ष्यति। निमित्तेषु च सर्वेषु अमृतेशं यजेत् च कामरूपं सदा यस्मात् आप्नुयात् सर्वकामानवाप्नुयात्। प्रजानां रक्षणार्थाय शालीनां चापि सम्पदे सुतपत्नीषु रक्षार्थमात्मनो राष्ट्रवृद्धये
इन्द्ररूपं यजेत् तत्र विजयार्थं नृपस्य च गो ब्राह्मणेषु रक्षार्थम् आत्मनः स्वजनेषु च महानवम्यां पूजयेत् कुर्यागेन वेश्मनि पूर्वोक्तं समवाप्नोति आयुरारोग्यसम्पदम् अस्त्रयागः प्रकर्तव्यः प्रयत्नात् सिद्धिहेतवे अस्त्रसिद्धिमवाप्नोति प्रयोक्ता फलमश्नुते यदा मृत्युवशात् कालेन कलितो नृपः अरिष्टचिह्नितात्मा वै देशो वा तत्सुदादयः ब्राह्मणादिषु सर्वेषु नाशे जनपदस्य च काव्यादिषु च सस्येषु फलमूलोदकेषु च दुर्भिक्षव्याधिकार्येषु उत्पातेषु महत्सु च तदा निराजनं कार्यं राज्ञो राष्ट्रविवृद्धये राज्ञः नीराजनं कार्यं राज्ञः नीराजनं क्रियते राज्ञः पदं नास्ति राज्ञो नीराजनं कार्यं तदा नीराजनं कार्यं राज्ञो राष्ट्रविवृद्धये राज्ञः षष्ट्यन्तं वर्तते यद्वा राज्ञः नीराजनं कुर्यात् राजा नीराजनं कुर्यात् येषु शाल्यादिषु फलमूलोदकेषु दुर्भिक्षव्याधिकार्येषु महत्सुत्पातेषु नीराजनं करणीयम् इति लिखितम् अभिषेक वारिणा अंजन सर्वदोषाणां निवारणं शेषेण यजनं तत्र तद् वक्तुम् उपक्रम्यते पूर्ववद्यजनं कृत्वा कलशेनाभिषेचयेत् निःशङ्को निर्जने रात्रौ शुभर्क्षे च तथानुशके पुण्याः शब्दैश्च वेदमङ्गलनिस्वनैः अभिषिञ्चेत् तु राजानम् सिद्धार्थान् जुहुयात् बहून् नीराजनविधानेन नामाङ्के संस्कृते शिवे वह्नौ संस्कृत्य वह्नौ संलुब्धमनसा अजांश्च प्रोक्षयेत् बहून् इत्यर्थं भूतसङ्घस्य मन्त्री रक्षार्थमुद्यतः काकुनोक्त्यांशगत्या वा विज्ञाय शकुनं हितं यक्षेन्द्रशिववारुण्या निर्यातः सर्वसिद्धिदः अथ पूर्वोक्तविधिना गृहे यागं तु कारयेत् यावत् सप्ताहिकं देवी भूरिहोमेन सिद्धिदम् एतावता 11 श्लोकपर्यन्तं येषां शकुनं हितं शकुनेभ्यः यत्तत्र नीराजन राज्ञाम् अभिषेकादिभिः यदानीम् अपशकुनं निर्गच्छति तत् यज्ञैः तत् शाकुनिकेभ्यः तत्सर्वं ज्ञात्वा तस्य समापनं कुर्यात् तदनन्तरं सर्वसिद्धि सर्वापि सिद्धयः प्राप्यन्ते नीराजनवन्ताम् अग्रे अथ पूर्वोक्तविधिना अथ पूर्वोक्तविधिना गृहे यागं तु कारयेत् यावत् साप्ताहिकं देवी भूरिहोमेन सिद्धिदम् अन्यस्या अस्याचला महालक्ष्मी राज्यं वा अभीप्सितम् होमान्तरिक्षस्य प्राप्नुयात् नृपति सुखी तत्र ये सप्ताहयागं प्रोक्तम् एकप्रतिदिनं चतुर्वारम् एकसप्ताहपर्यन्तं यदि यज्ञः क्रियते मृत्युञ्जयमन्त्रस्य जपः अनुष्ठान पूजनादिकं तेन वैकल्पिकेन अथ पूर्वोक्तविधिना अपरः प्रकरणं वर्तते पूर्वोक्तविधिना गृहे यागं कारयेत्
इदानीं गृहयागं भवति। राज्ञाम् अभिषेकः अरण्यादौ भवति। गृहयागे चतुर्यामे चतुर्वारम् एकसप्ताहपर्यन्तं यदि यज्ञादिकं क्रियते तेन भौमान्तरिक्षसिद्धिं प्राप्नोति, सुखी जीवति और प्राप्नुयात् नृपतिः पतिः प्राप्नुयात् सुखी। नृपतिः सुखी। एतावता अरण्यादौ यागः करणीयम्। अरण्यादौ तत्र अभिषेकः यागादिकं नीराजनं तत्सर्वम् अरण्ये भवति। तदनन्तरं स्वगृहे करणीयम् एकसप्ताहपर्यन्तं। तेन प्राप्नुयात् नृपतिः सुखी। तद् भवतां पाठे किमस्ति? प्राप्नुयात् प्राप्नुयात् नृपतिः सुखी। नृपतिः सुखी। स्वगृहे नाम ये प्रासादादौ। प्रसादे पूर्वोक्तान् नाशयेत् दोषान् देवी नास्त्यत्र संशयः। देवी नास्त्यत्र तेषु संशयः। मध्ये यजेद् यस्मात् सदा वर्धेत गोकुलम्। जी। तो अनेन गृहयागेन स्वगृहे यागः यद्यागः क्रियते तेन तेषु मध्ये गोषु मध्ये यजेद् गोषु मध्ये यस्मात् सदा कुर्यात्। सदा गोष्ठे वर्धेत कुर्यात् गोकुलम्। तेन गोवंशस्य वृद्धिर्भवति। सिन्दूरगैरिकम् अभिमन्त्र्य अभिमन्त्रेव शृङ्गोर्गे मन्त्रवित्। गवां शृङ्गे तस्य जी। उपलिपेत योजयेत। अश्वानामपि पूर्वोक्तविधिना अभिमन्त्रणं कुर्यात्। मन्त्रेण कलशम् अभिमन्त्र्य, कलशं मृत्युजित् मन्त्रेण अभिमन्त्र्य तेषां मूर्ध्नि अश्वानां मूर्ध्नि अभिषेकं तेषां कुर्यात्। सिद्धार्थो जपात् मन्त्रजप्तस्तु कण्ठे कार्योऽथ मूर्धनि सर्वदोष विनिर्मुक्तान् गजांश्चैव तु रक्षति। एवं गजानामपि रक्षाम् अजादीषु पशुषु एवं रक्षां सर्वेषु कारयेत्। जी। सर्वप्राणिषु रक्षार्थं योक्तव्यो नृपतेः सदा। महाशान्तिर् महाशान् भवेत् तेषां भवेत्। दुर्भिक्षं नश्यति क्षणात्। जी। महाभयेषु सर्वेषु भूकम्पोल्कानिपातने अतिवृष्टावनावृष्टौ मुषुकादिभयेषु च अकालोत्पन्नपुष्पादौ देवैर्नष्टैश्च खण्डितैः ज्वरलूतादिदोषैश्च अपमृत्युभिरेव च दुःखैर्नानाविधैश्चैव आघ्रातं मण्डलं यदि कर्मदोषाश्च ये केचिद् ग्रहदोषास्तथागता तिरोभावस्तथोत्पन्नो मन्त्रचित्रं तथागतम् नागादिविषदोषाश्च कीटविस्फोटकादयः वातपित्तविकाराश्च श्लेष्मदोषाश्च सर्वतः हर्षासिचक्षुरोगाश्च तथा विसर्पकादयः व्याध्यन्तराणि दोषाश्च क्षतजात्यः सहस्रशः व्याधयश्च शोकाद्याश्चित्तनाशकः अविशप्ताश्च देवाद्यैर्ब्राह्मणाद्या यदा जनः यदा तु पूर्ववत्यागः कर्तव्यः शान्तिहेतवे तत्यहं हवनं कार्यं राज्ञां राष्ट्रविवृद्धये सुखेन भुज्यते राज्यं नात्र कार्या विचारणा सकृतपूजनमात्रेण नश्यन्ते हिंसकादयः नष्टादशदिशो यान्ति सिंहस्येव मृगादयः सतताभ्यासयोगेन दारिद्र्यं नश्यति कुलात् यस्मिन् देशे च काले च निवसेन्मन्त्रवित् सदा ईतयो व्याधयश्चैव खार्कोदास्तस्य वाग्रः खार्गोदा ग्रहा भवन्ति ते योषितजनान् आविश्य तेषां द्वारेण बाधां कुर्वन्ति। खार्गोदा शाकिन्यो किन्यो विविधा यक्षः पिशाचा पिशाचः राक्षसास्तथा
बालग्रहाश्च विस्फोटः यन्तराश्चापराश्च ये सर्वाणि विषजातानि दुर्भिक्षं ग्रहपीडनम् सर्वं न प्रभवेत् तत्र मन्त्रवित् सन्निधानतः स पूज्यः सर्वजन्तूनां तत्र भूपतीनां च सर्वदा। खार्कोदाः अग्रे किं वक्ष्यति? टीकायां खार्कोदाः परप्रयुक्ता यन्त्रः अच्छा यन्तरा घना अत ईदग वाच आचार्य स सपूज्य पूज्यः सर्वजन्तूनां यः भूपतीनां च प्रत्यामस्य सर्वदा। पूजनं करोति मृत्युजित् भट्टारकस्य पूजनं करोति मण्डलं आघ्राय अत्र आघ्राय इति मण्डलस्य पुरा वर्णनम् आगतं त्रिकोणं षट्कोणं द्वादशकोणं जी द्वादश तदनन्तरं 32 कोणात्मकं मण्डलं पुरा इति यन्त्रं प्रोक्तं तत् अनेन द्रव्येण किं हरिद्रा कुङ्कुम इत्यादि चूर्णे निर्माय तस्य घ्राणेनापि महत् सौभाग्यं भवति बाधा च अपगच्छति। जी यस्मिन् देशे च काले च निवसेत् मन्त्रवित् सदा अस्य मन्त्रस्य ज्ञाता यस्मिन् देशे यस्मिन् काले निवसति ईतयो व्याधयश्चैव ईतयः इति अतिवृष्टि इत्यादि बाधा व्याधयः खर्गोदाः शाकिन्याः विविधा पिशाचा राक्षसाः बालग्रहाः विस्फोटाः दुर्भिक्षं ग्रहपीडं तत्सर्वं तत्र न प्रभवति। जी सैव मन्त्रवेत्ता सर्वजन्तूनां पूज्यः विशेषतः भूपतीनां स पूज्यः भवति। दानपूजनसन्मानैः समय ही पूज्यते यदि तेन पूजितमात्रेण सर्वे सर्वे मन्त्राश्च मन्त्राश्च पूजिताः यः एनं भवन्ति। विधानं जानाति सम्यक् विधानं जानाति तस्य पूजनेन सर्वेपि देवताः पूजिताः भवन्ति मन्त्राः पूजिताः भवन्ति सुखदारूढा तन्मुखान् तन्मुखान् संस्तु पूजयेत्। पूजयेत्। सर्वत्र छेदकर्तारो ग्रहा हिंसन्ति साधकम् तस्मात् ग्रहाणां दातव्यं सदैवोदकमोदनम् इष्टाग्रहा हि तृप्यन्ति तृप्ता न भवन्ति हि तदा रक्षा तु कर्तव्या दैशिकेन महात्मना रक्षा तु तथिता देव प्राणिनामनुकम्पया कीदृशी प्रोच्यते सा तु कस्य वा क्रियते कथम् व्यापकः पुरुषः प्रोक्तो यमूर्तः सर्वदेहिनाम् देहि बाह्यान्तरस्थोऽसौ निर्गुणो यः शरीरवान् कथं तु क्रियते तस्य रक्षा कस्माच्च रक्ष्यते शरीरं सकलं वाथ रक्षितव्यं कथं च तत् इत्यादिमहाभूतैर्निर्मितं चोदितं किल अन्यस्थितियो वा रक्ष्यः कस्मादेव कथं विभो कस्माच्च रक्षणीयः स्यात् केन वा वद शूलधृक् एतत् सर्वमशेषेण का रक्षा भगवन् वद नो देवी परं प्रश्नं न पृष्टोऽहं सुरासुरैः गरुडाद्यैः तथा शिष्यैर्बहुभिर्मुनिभिर्न च तदद्यते प्रवक्ष्यामि शृणुष्वायतलोचने व्यापकः पुरुषः सूक्ष्मो निर्गुणो निष्क्रियोऽचलः किन्त्वाणवस्तथा कार्मो माय्यस्त्रिविधो मलः तत्सम्बन्धाः समलिनो यः स्वतन्त्रोऽप्यशक्तिमान् अविशुद्धो यसौ तस्मान् मलत्रयनिरोधतः निर्मलो वा कथं सक्तो भोगेषु एतत् विरुध्यते भो भोगी च चेत्तु विकल्पो भोग उच्यते
कल्पमात्रः संसारः पशुः संसरणं सदा संसार्यस्य च बद्धस्य निर्मलत्वं च न युज्यते मानवोऽयं मलः सूक्ष्मः कार्यतो युपपद्यते अविलासस्ततो कार्यो भोगादौ सह प्रवर्तकः कर्मं यद्भोगकार्यं तत्तेजकालशरीरतः कलादीयत् प्रतिप्यन्तं मायाकार्यं विदुर्बुधः एवं मलत्रयोपेतः संसारे संसरेतणो कोशकारः कृमिर्यतवत् आत्मानं वेष्टयेत् दृढम् तद्वेष्टनेन शक्तोऽसौ तथात्मा पाशपञ्जरै यावन्न चेश्वरो देवो यनो गृह्णाति शक्तिमान् तावद्बलावगूहेन गूहितस्तिष्ठते पशुः अथ चेन्नेश्वरः कश्चित् स्वतन्त्रमखिलं जगत् नियमः कारणानां तु न भवेत् असमञ्जसम् बलिवर्गो यथा कश्चिद्बध्यते पाशबन्धतः शनैः संयोजितो भोगैरस्वतन्त्रस्तथा पशुः ग्राह्यस्य पाशः तस्य ये स्पष्टं जातं जी ग्राह्यस्य नयस्य पूर्वं यदासीत् ताणवो यं मलः सूक्ष्मः कार्यतो युपपद्यते जी अभिलाषरूपतः कार्यो भोगादौ न प्रवर्तकः जी भोगादौ सप्रवर्तकः जी रक्षा कस्य भवति कस्य रक्षकः इति प्रश्ने सर्वादौ मलत्रयम् उक्त्वा तेन आविष्टः किं भवति यावत् ईश्वरः तं नानुगृह्णाति तावत् पाशबद्धः भवति जी यावत् न चेश्वरो देवो अनुगृह्णाति शक्तिमान् तावत् गुहितस्तिष्ठते पशुः तावद्बलावगूहेन गूहितस्तिष्ठते पशुः अथ चेत् नेश्वरः कश्चित् स्वातन्त्र्यम् अखिलं जगत् नियमः नियमः कारणानां तु न भवेत् असमञ्जसम् असमञ्जसम् यदि ईश्वरः एव अनुग्रहकर्ता ईश्वरः न स्यात् चेत् तर्हि किं स्यात् असमञ्जसः स्यात् कोऽपि जी कारणादि अभावात् असमञ्जसः स्यात् सर्वं स्वातन्त्र्येण यदृच्छावादः सर्वत्र प्रसज्येत जी बलिवर्गो यथा कश्चित् बध्यते पाशबन्धतः ऋणैः संयोजितो भोगैरस्वतन्त्रः तथा पशुः ग्राह्यस्य पाशः तस्य ग्राहकः कश्चिदुत्तमः समर्थोत्तिष्ठते यदवत् तदुग्रहे सर्वेषां सर्वकृतशक्तः सर्वकृच्छक्तः स्वशक्त्या गृहीतः शिवः अवियुक्ता तु सा तस्य निजरश्मिरवेदिवः दाह प्रकाशके वह्नौ ऊष्मानैव वियुज्यते तद्वद ईशस्य सा शक्तिरवियुक्ता शिवात्मिका जगतः कारणं देवी सेवैका बहुभिः स्थिता इच्छा ज्ञानप्रिया रूपा कृत्यभेदेन वर्तते अघोरा सा भवतीच्छा व्यापिका समवायिनी घोरा ज्ञानस्वरूपा तु सा परिग्रहवर्तिनी घोरतरा चान्या क्षोभिका सा क्रियात्मिका
सा रक्षा सर्वभूतानां सर्वरक्षा सुरक्षिणी। ये अघोरमन्त्रे या शक्तयः सन्ति जी। अघोरेभ्यो घोरघोरतरस्य च किं वर्तते सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्रूपेभ्यः। अत्र घोराशक्तिः और घोरतरा शक्तिः अघोरा सा भवदिच्छा भवदिच्छा व्यापिका इच्छाशक्तिः समवायिनी समवायिनी घोरा ज्ञान स्वरूपा। शक्तिः इच्छाशक्तिः सर्वव्यापिनी समवायिनी इच्छाशक्तिः घोरा ज्ञानस्वरूपा जी। सा परिवहवर्धिनी परिग्रह वर्धिनी घोर घोरतरा चान्या शोभित शोभिका सा सा क्रियात्मिका। क्रियात्मिका जी। अघोरा इच्छा शक्ति घोरा ज्ञान जी। शक्ति घोर घोरतरा क्रियात्मिका। क्रिया शक्ति सा रक्षा सर्वभूतानां सर्वरक्षा सुरक्षिणी। पुरा यत् प्रश्नस्य उपक्रमः आसीत् कः रक्षते कस्य रक्षा भवति किं रक्षा भवति अत्र अघोर इति घोरा अघोरा घोरतरा इति तिसॄणां नाम रक्षा जी। रक्षा भवति इति भगवान् उत्तरं ददाति। सा च दीक्षा समुद्दिष्टा दानक्षपणलक्षणा। दीक्षा नाम दीयते सा रक्षा सर्वभूतानां सर्वरक्षा सुरक्षिणी जी। सुरक्षिणी सुरक्षिणी। सर्वरक्षा सुरक्षिणी। पुनः च नैतदित्याह शक्तिपातवशात् प्रत्यभिज्ञाता सती सर्वाणि संसार भवनी रक्षिता संसार भवनी रक्षिता इति तदा सक्ता एव सुष्ठु रक्षकेयं तात्विकी माह। तो एवं विधाया रक्षा भवति सा तात्विकी रक्षा भवति। तत्त्वतः किं नाम रक्षा इति ज्ञानेच्छा क्रिया इत्यादि इच्छा ज्ञान क्रिया इति परेभ्यः घोरा घोरतरा और घोरतरा इत्यादि शक्तिभिः रक्षिता रक्षणम् एव तावत् पारमार्थिकी तात्विकी रक्षा भवति। सा च दीक्षा समुद्दिष्टा सा रक्षा एव दीक्षा। दानक्षपण लक्षण ये ज्ञानम दीयते और पापा निरस्यन्ते क्षपणं भवति। परा दानम भवति शिव दानं शिवत्वाभिव्यक्तेः शिवत्वाभिव्यक्तेर्दानं क्षपणं तु पाषाणां पाषाणां क्षपणम् और शिवात्मा अभिव्यक्तेः दानं। दानं। सा एव रक्षा दानक्षपणधर्मात् दीक्षा अपि भवति। अनेनैव प्रकारेण सर्वदोषनिवर्हिणी व्यापकस्य मतः पुंसः सा रक्षा न विरुध्यते। अनेन दानक्षपणसामान्यात् सर्वदोषाणां निवारणात् सा रक्षा एव दीक्षा भवति। पुनरन्यां प्रवक्ष्यामि रक्षां सर्वासु रक्षिणीम्। एतावता या रक्षा प्रोक्ता सा एव रक्षा दीक्षा भवति। कथं दीक्षा भवति? क्षपण दान क्षपण धर्मत्वात् शिवत्व शिवत्वाभिव्यक्तेः दानम और पाषाणां क्षपणात् सा दीक्षा सा एव दीक्षा सा एव रक्षा। इदानीम् अपरा दीक्षा कथ्यते। अनेनैव प्रकारेण पुनरन्यां प्रवक्ष्यामि रक्षां सर्वासु रक्षिणीं। किमस्ति?
मलत्रय निरोधेन नाना कर्म कर्म फलोदय फलोदयात् शब्दादि विषयाणां च इंद्रियाणां इंद्रियाणां प्रवर्तते स्थितपुंड्रीकमध्यस्थो हम्म, धर्मप्रवर्तकः हम्म, रागद्वेषाविभूतस्तु त्रिधान्तःकरणावृतः हम्म, कार्यकारणसम्बद्धः करणैर्भूतसंयुतैः निर्बद्धश्चिन्मलेनैव शतशोथसहस्रशः हम्म, कार्याकार्यान्तरशतैर्धर्मा धर्मविचेष्टितैः हम्म, धर्माधर्मविचेष्टितैः प्रलुप्त निज निज चैतन्यो चैतन्यो जीव जीव इत्यभिधि इत्यभिधीयते। ये राग द्वेषादिभिः प्रियंतर अंतःकरणेन कार्यकारणसम्बन्धात् करणैः संयुक्तः निबद्धाक्षी निबद्ध किं वर्तते निबद्धश्चिन मलेनैव चिन्मलेनैव मलेन मलेन इव निबद्धः सहस्रशः शतशः कार्याकार्यान्तरैः धर्माधर्म विशेषितैः विशिष्ट तस्य निजचैतन्यं प्रलुप्यते। तो लुप्यते। यदानीं तस्यैव परमेश्वरस्य निजचैतन्यं प्रलुप्यते स एव संसारी जीव पशुः जीव इत्यभिधीयते। तस्य रक्षा समुद्दिष्टा एतावता सामान्य केवलं रक्षा सामान्यं रक्षा आसीत्। जी इदानीं पारमार्थिकी रक्षा उच्यते। तस्य रक्षा समुद्दिष्टा मलैस्त्रिविधविस्तरैः मंत्रैर्विविधस्तरैः धारणा यन्त्रतन्त्रैश्च शिवेन परमात्मना जीवरक्षा तु सा प्रोक्ता क्रियाशक्ति क्रियाशक्तिर्महेश्वरी अन्या जीव रक्षा ये सूक्ष्मतरा रक्षा भवति जीव रक्षा जीव भावस्य रक्षा त्रिमलावृतत्वेन क्रियाशक्तिर्महेश्वरी त्रिमलावृतत्वेन कृतो निर्मलावृतत्वेन कृतो यो नानाकर्मफलानां सुखादिसंविधभागानाम् उदयो अविमुखी भावः ततो हेतुर्भोगसाधनानां शब्दादिगोचराणां चक्षुरादीनां यप्रकर्षेण आसंगेन वर्तते। अतश्च ऋतस्थोऽपीन्द्रियवृत्त्यैव धर्माधर्मयोः प्रवर्तक उल्लासकः अत एव सुखदुःखानुशायी रागद्वेषाभ्याम् अभिभूतः अध्यवसाया अध्यवसायाति व्यापार बुद्ध्याद्यन्तः कृतिपरवशः कार्यैः रूपादिभिर्विशैः कारणैश्च कारणस्कन्धपक्षस्थैर्बुद्ध्याद्यहङ्कारतनमात्रैः सम्बद्धः तथा करणैः स्त्र्योदशभिः पृथिव्यादिभूतसंश्लिष्टैर्निश्शेषेण बद्धः पुर्यष्टक स्थूलदेहरूपतामापादितः पुर्यष्टकः सूक्ष्म शरीरम जी पुर्यष्टक स्थूलदेह स्थूलदेह एतावता जीवरक्षा अपि पुर्यष्टकस्य एव रक्षा भवति। जीवरक्षा पुर्यष्टके जीवः भवति। जी जीवरक्षा तो सा प्रोक्ता क्रियाशक्तिर्महेश्वरी सा जीवरक्षा एव पुर्यष्टकाकार पुर्यष्टक चैतन्य रूप अन्या रक्षते आत्मा रक्षते अग्रे स पुस्तके स्पष्टं न मुद्रितम्। सर्वेण एतेन हम्म, इत्याभासात्मना चिन्मलेन हम्म, शतश इति हम्म, रागवृत्ति प्रपंचरूपेण हम्म, तथा कर्तव्य विशेषरूपैर्संख्यधर्माधर्मोत्थापकैः हम्म, वाग्बुद्धि शरीर व्यापार रूपैर्विचेष्टितैः हम्म, प्रलुप्तम् शून्यादेर्गुणभावमापन्नं निजं सहजं यत्त्वकर्तृत्वात्म
चैतन्यं यस्य स जीव इत्युच्यते। तस्य च परमात्मना शिवेन मंत्र तंत्र व्यापार रूपा जीवः पुर्यष्टक चैतन्य रूप आत्मा रक्ष्यते यया सा तदाख्या या शक्ति रूपा महेश्वरीति प्रभविष्णु रक्षा उक्ता। प्रभविष्णु महेश्वरीति प्रभविष्णु रक्षा उक्ता एतावता जीवरक्षा प्रोक्तम्। शरीररक्षाया प्रकरणं श्वः भविष्यति। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे। नारायण। प्रणम्य नमो नारायण।